अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टं सुरपूर्णाकुलक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विस्मयसमुपस्थितम् अनार्यजुष्टं स्वर्गं कीर्तिकरमर्जुन। क्लैब्यं मास्म गमः पार्थ न तत्त्वयुयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथम भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। कुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्ष्यं पीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीये भोगान् रुधिर प्रदिग्धान्। न चैत दिद्भः कतर्नो गर्यो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्य दोषोपहत स्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः। यच्छ्रेयश्चानिश्चिन्तं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्याद् मुक्षोषणमिन्द्रियाणाम् अवाप्य भूमाव स्वपत्तनमृधं राज्यं सुराणामापि चाधिपत्यम्। संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्सि इति गोविन्द मुक्त्वा तूष्णीं बभूव। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाससे गतासूंश्च नानुशोचन्ति पंडिताः। न त्वयैवाहं जातु नाशं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तर प्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शातु कौन्तेय शीतोष्ण सुख दुखदाः आगमापायिनो नित्यांस्तास्थिति क्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ सम दुख सुखम धीरम सो मृत्युआय कल्पते। नाशतो विद्यते भावो ना भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तवन योत्स तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशं व्यवसायस्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्मादुध्यस्व भारत। य एनं व्यक्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूत्वा भाविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं य एनं जम वयम् कथं स पुरुषः पार्थ कं घाति यति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्त्यापो न शोष्यति मारुतः। अच्छेद्यो यं दाह्यो यं क्लेद्य शोष्य एव च नित्यः सर्वगतः स्थाणुर्चलोऽयं सनातनः। अव्यक्त्यो यं चिन्त्यो यं विकार्यो यमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुं मर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुं मर्हसि। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्माद् परिहार्येऽर्थे न त्वं शोचितुं मर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्त निधनान्येव तत्र का परिवेदना। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चेन मन्यः शृणोति श्रुत्वापयनं वेदना चैव कश्चित्। देहि नित्यं वध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुं मर्हसि। स्वधर्मपि चावेक्ष्य न विकम्पितुं मर्हसि। धर्म्याद्धियुद्धात् श्रेयोऽन्य तच्छत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारं पावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अथ चैतमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापं वापस्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते वयाम संभावितस्य चाकीर्तिर्मरणादतिरिच्यते। भयाद्रणा दुपर्तं मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्य वादांस बहुन वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। हतो वा प्रापस्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुख दुःखे समे कृत्वा लाभा लाभौ जया जयौ ततौ युद्धाय युज्यस्व नैवं पापं वापस्यसि। एषा ते भीहिता सांख्ये बुद्धिर्योगे त्विमां शृणु। बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रम नाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपस्य धर्मस्य त्रायते महतो भयात्। व्यवसायित्मिका बुद्धिरेके कुरुनन्दन बहुशाखा हिणन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त विपश्चितः वेदवादर्ता पार्थ नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपरा जन्म कर्म फल
फल प्रदाम क्रिया विशेष बहुलाम भोगैश्वरी गतिम प्रति भोगैश्वरी प्रसक्तानाम त्वया प्रहृत चेतसाम व्यवसायत्मिका बुद्धि समाधौ न विधीयते त्रैगुण विषया वेदा निस्त्रय गुण्यो भवार्जुन निर्द्वंद्वो नित्य सत्वस्थो निर्योग क्षेम आत्मवान यावानर्थ उत्पाने सर्वतः संप्लुतोदके तावान सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फल हेतुर्भुर्मा ते संगोस्तु कर्मणि योगस्थः कुरु कर्माणि संग त्यक्त्वा धनंजय सिद्ध सिद्धयोः समो भूत्वा समत्वं योग उच्यते दूरेन ह्यवरम कर्म बुद्धि योगात् धनंजय बुद्धो शरणं न विच्छक् कृपणा फल हेतवः बुद्धि युक्तो जहाति उभय सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम कर्मजं बुद्धि युक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बंध विनिर्मुक्ताः पदम गच्छन्त नामयम् यदा ते मोह कलिलं बुद्धिर्वती तरिष्यति तदा गतांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वापस्यसि अर्जुन उवाच स्थित प्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थित धीः किं प्रभासेत किमासीत व्रजेत किम श्री भगवान उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्नेवात्मना तुष्टः स्थित प्रज्ञस्त दोच्यते दुःखेष्वनुद्विग्मनः सुखेषु विगति स्पृहः वीतराग भय क्रोधः स्थित धीरु मुनिरुच्यते यह सर्वत्रान् भी स्नेहस्त प्राप्य शुभाशुभम नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहर्ते चायं कुर्मुंगानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोप्यस्य परम दृष्ट्वा निवर्तते यततो हपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रशभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वसेहि यसेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगेस्तु सुपुजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृति भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति राग द्वेष युक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवस्यैर्विधेर्यात्मा प्रसादं धिगच्छति प्रसादे सर्व दुःखानां हानिरस्योपजायते प्रसन्न चेतसो ह्याशो बुद्धिः परिवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां हि चर्तां यन्मनोनु विधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियानिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानं चल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामा यं प्रविशन्ति सर्वेषु शान्तिमाप्नोति न काम कामी विहाय कामन्यः सर्वान् पुमांश्चरित निःस्पृहः निर्ममो निरहङ्कारः सो शान्तिं धिगच्छति एषा ब्राह्मी स्थितिः पार्थ नयनां प्राप्य विमुह्यति स्थित्वा स्यामन्त कालेऽपि ब्रह्म निर्वाणं मृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्यायः।